सर्वेभ्यः नमो नमः। सुप्रभातञ्च। अथ भारतीये नाट्यशास्त्रे अवनद्धविधिः नाम 33तम अध्यायस्य तृतीयभागं शृणुमः। शृङ्गारहास्ययोगे वाद्यं योज्यं तथाड्डिते मार्गे वीराद्भुतरौद्राणां वितस्तमार्गेण वाद्यं तु करुणरसेभिः वाद्यं योज्यं ह्यालिप्तकरणमार्गे तु बीभत्सभयानकयोस्तथैव नित्यं हि गोमुख्यां रसभावसत्त्वयोगं दृष्टाभिनयं गतिप्रचारांश्च वाद्यं नित्यं कार्यं यथा यथं वाद्ययोगज्ञैः एवं प्रहतविधानं कार्यं मार्गाश्रितं बुधैः सम्यक् वक्ष्याम्यतश्च भूयो दर्दरपणवाश्रितं वाद्यम् अतिवादितमनुवाद्यं समवादितमुच्यते पणवाद्यं तत्रातिवादितं स्यान् मुरजानामग्रतो यत्त्वनुगतं मृदङ्गैरनुवादितमुच्यते तु तद्वाद्यं समवादितं मृदङ्गैर्ज्ञेयं साम्येन यद्वाद्यं कखग टढणा देह्ना नरलाः कलिलं धृणेदि किदिकिह्नाः एते वर्णाः पणवातोद्यविधाने विधातव्याः धो धो नाधो किहुलं प्रहुलं ह्नह्निति रिनिति रिनिधह्ने कथित्वा ढेढेणाणां पणववाद्यं तस्य प्रहतं कार्यं कनिष्ठिकानामिकाग्रकोणेन नानाकरणविभागैः पणवे शिथिलाञ्जिते तज्ञैः वादककनिष्ठिकाभ्यां शीघ्रगदाभ्यां तु करणगतवर्णाः शेषास्तु वादनकृताः स्मृताः प्रहाराश्च वाद्यानां कोणानामिकवाद्यं मध्याङ्गुल्यादिवादनं कार्यं कोणानामिकवाद्यं शुद्धं प्रहतं भवेदेतत् भ्रान्तकयोगाधिकिहुलमित्येतत् भ्रान्तवादनाग्रकृतं रिभितकरणानुविद्धस्तत्राभ्यस्तोद्रकारस्तु शीघ्रकरणानुविद्धेर्द्रेकारस्तूर्ध्वहस्तसंयोगात् स तु वादकेन वाद्ये धुर्येण विशेषतः कार्यः स्वञ्जितकक्ष्यौ पणवौ कृत्वा धुर्यपरिवादकाभ्यां हि रणनकिनिकिना इति प्रहारा विधातव्याः अञ्जितकक्ष्ये पणवे रेफस्तोर्थे गृहे तु हस्योर्थे कार्यामयूरककरास्तथा प्रहारा विधातव्याः कृत्वा शिथिलां कक्ष्यां कार्यस्तु कनिष्ठिकाग्रकोणेन तेनैव छद्रेह्रेद्धो दागे इत्यञ्जितेनैव अञ्जितशिथिले कठना किनिकिन्निकृतः पुनः प्रहारास्तु भ्रान्तककरणेन तथा स्वञ्जितकक्ष्ये च शिथिले च अञ्जितकक्ष्ये पणवे कखरटनकृत्याः मताः प्रहारास्तु भित्ते इति प्रहादा पणवे तु सदा शिथिलकक्ष्ये कखरटकृताः प्रहाराः सोच्छ्वासे हि पणवे विधातव्याः शेषा भ्रान्तकयोगाः संयुक्ता संविधातव्याः डङ्गारेण स्वनजं वाद्यं कक्ष्याञ्जिते तु सम्भवति हेन नकारो युक्तो ह्न
इति च पणवे प्रहारः स्यात् तिर्यगृहीतवादनमुखवर्तित इष्यते तकारस्तु तहुलं तहुलं क्रमशशैवं ह्येते प्रहारास्तु एवं पणवे वाद्यं विधिवत् संक्षेपतो यथाभिहितं वक्ष्याम्यतः परमहं दर्दरवाद्याक्षराण्येवम् रेक्लदिक् कखनो तखनो धनमो गोणेह धिह्न संयुक्ताः इति दर्दरे प्रहाराः कार्यामुक्ता निषण्णाश्च कार्यास्तत्र निषण्णा रग्रथ्रः नेति दक्षिणकरेण वामेन गोमदोधा न नखस्पृष्टः प्रहारोग्रे मुक्तौ ते त्रिभवेन्निपीडने वै करद्वयेनाविधिमुक्तप्रहतं स्यादनुस्वने ताडिते चैव स्यात् पीडिते च धिह्नेत्ये तन्मुक्ते तथा विमुक्तेऽपि शेषा भवति मुक्तास्तक्ला इति चैव निगृहीते शीघ्रकरणानुबद्धस्थितिरेव हि निःस्वनः खलितकं स्यात् इति दर्दरे प्रहाराः समासतास्तत्र विज्ञेयाः एवं त्वसङ्गरकृता प्रहारशुद्धिः कीर्तिता तज्ञैः दर्दरपणवमृदङ्गैर्मिश्रितवाद्यं प्रवक्ष्यामि तत्र व्यक्तिभावं वाद्ये गच्छन्ति मिश्रिताः केचित् युगपत्करणाः केचित् पद्यायकरणास्तु एकैकसम्प्रयुक्तं वर्णानगदास्तथैव सम्पृक्ताः खोन्द्रेरेन्दो खोको किहुलं तकिता मृदङ्गे अथ दर्दरेऽपि धिं धिं क्लेते पणवे तु संयुक्ताः ढणखे खोदे दोदे दिधिरे दिधि दिधि विमिश्रास्तु एभ्यो येन्ये शेषास्ते मिश्रा एव नित्यशः कार्याः पूर्वेऽपि च मिश्रित्वं व्रजन्ति सर्वे यथा योगम् अथ युगपत्करणानि तु कह्नघ्ने कुकुधनं ध्रलं दोह्नं कहुलं ह्नह्ना दोदो एवं योग्यास्तु पणवेऽपि धुर्यकृतं तु क्रमशः करणं परिवादकेन कर्तव्यं कोखो दोदो धोणः नेतिकि किनिकिह्नितिकिताश्च पणवानामनुबद्धे कार्यं धुक् धुः नकेति वाद्यं तु भ्रयः प्रतिकृतिभेदो मार्दङ्गिकदर्दरिभ्यां च यद्यत् कुर्यान्मुरजे प्रहारजातं गतिप्रचारेषु अनुगतमक्षरवृत्तं तदेव वाद्यं तु पणवेऽपि न हि चित्रं कर्तव्यं गतिप्रचारेषु वादनं तज्ञैः समविषमं तत्र हि यत्तल्लक्ष्यं पादसञ्चारे उपरि करणे यथेष्टं कर्तव्यस्तु पणवो मृदङ्गेषु तत्र प्रहारकरणैर्मृदङ्गवाद्यं विधातव्यं प्रायेण सर्ववाद्येष्वादौ पणवग्रहः प्रयोक्तव्यः वक्ष्याम्यतः परमहं तु लक्षणं करणजातस्य रूपं कृतप्रतिकृतं प्रतिभेदो रूपशेषमुखश्च षष्ठी च प्रतिशुष्केत्येवं ज्ञेयं करणजातं तत्र रूपं नाम विभक्तवर्णं यथा दें खं किड्डिमा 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 खडत्थिमत्थिडच खदुगुदु किटिकटकृह्णं दोधे दोधे तथा दोक्ले कृतप्रतिकृतं नाम यत्रैकं करणं
त्रिपुष्करम् अप्युद्भाव यदि यथा दं दं धुं धुं खुं खुं खुणमणकमधिमतितोडमत्थितकं गुदुखे किहुले दोह्नं दोधो दोधो नखे वाद्यम्। प्रतिभेदो नाम युगपत्कृते करणे मृदङ्गानां यदुपरि करणेन गच्छति यथा दाधा धोधो दनिधा ध्वनिधा मडगदमधिङ्घटे खो खो एभिः करणविशेषैः प्रतिभेदो नाम विज्ञेयः। रूपशेषो नाम करणानाम विशेष यथा खुखुणं नन्नन्नं नन्नन्नं धिमडां धिमडां मडां मडां धेडां धे धेडमढिनधेह्नामिति वाद्यं रूपशेषस्तु। ओखो नाम सर्वभाण्डविधेयो द्रुतपाणिलयो नद्योऽघवत् यथा खं किड्डि मध्ध किड्डि किड्डि खे खद खुदु दे देण घाण दा धाण घो घो खदु गुदु खुदु गुदु खे निन एते तदौ खे च। प्रतिशुष्का नाम अनुस्वारो मार्दङ्गिक दर्दरवादकानां यथा खडमधि कुण्ण किड्डि खा खा कति कधिथिन नन कोण खोण खोणाखा कुड्डकिडि कुण्णकिडि कुडखे प्रतिशुष्काख्यं तथा करणम्। त्रियतिर्नाम समास्रोतो गता गोपुच्छा चेति। त्रिलयं नाम द्रुतो मध्यो विलम्बितश्चेति। त्रिपाणिकं नाम सपाणिरर्धपाणिरुपरिपाणिश्चेति। यदिलयपाणीनां त्रिविधः संयोगः स च त्रिप्रकारो भवति तद्यथा राद्धं विद्धं शय्यागतं चेति। समायतिर्द्रुतश्चैव लयो यत्र भवेदथ तथैवोपरिपाणिश्च राद्धस्यैष विधिर्भवेत्। स्रोतो गता यदित्यत्र लयो मध्यस्तथैव च समपाणिस्तथा चैव विद्धं वाद्यं तु तद्भवेत्। अर्धपाणिस्तु यत्र स्यात् तथा चैव स्थितो लयः यदिश्चैव तु गोपुच्छा वाद्यं शय्यागतं तु तत्। स्थिताल्लयात् प्रभृत्येषां प्रमाणं सम्प्रवर्तते। कार्याहानिः कलानां च शेषेष्वन्येषु पाणिषु यतयः पाणयश्चैव लया वै वाद्यसंश्रयाः यथा कामं हि कर्तव्या नाट्ययुक्तिमवेश्यतो। त्रिमार्जनं नाम मायूरी ह्यर्थमायूरी तथा कार्मारवीति च। तिस्रस्तु मार्जनाज्ञेया पुष्करेषु स्वराश्रयाः गान्धारोपाकमे कार्यः षड्जो दक्षिणपुष्करे ऊर्ध्वके पञ्चमश्चैव मायूर्यां ते स्वरामताः वामके पुष्करे षड्ज ऋषभो दक्षिणे तथा ऊर्ध्वके धैवतश्चैवम् अर्धमायूर्युदाहृता। ऋषभः पुष्करे वामे षड्जो दक्षिणपुष्करे पञ्चमश्चौर्ध्वके कार्यः कार्मारव्यास्वरास्त्वमी। एतेषामनुवादितु जातीनां यः स्वरो मतः आलिङ्ग्यमार्जनात् प्राप्तो निषादः स विधीयते। मायूरी मध्यमग्रामे षड्जे त्वर्था विधीयते। कार्मारवी तु कर्तव्या साधारणसमाश्रया स्वरास्थानस्थिता ये तु श्रुतिसाधारणाश्रयाः
त एव मार्जनकृताः शेषा सञ्जारिणो मताः वामके चोर्ध्वके चैव आहार्या लेपतस्वराः शैथिल्यादाय तत्त्वाच्च वध्राकोडनयापि च स्वराणां सम्भवः कार्यो मार्जनासु प्रयुक्तभिः मार्जना तु मृदाकार्या वामकूर्ध्वकयोः सदा। इति भारतीये नाट्यशास्त्रे अवनद्धविधिः नाम 33 अध्यायस्य तृतीयभागः समाप्तः। धन्यवादः।